Hello everyone, good evening. ଏ ହେଉଛେ ଅକ୍ଟୋବର ମାସ 10 ତାରିଖ। ଆଜି ଆମର୍ ଘରେ ତ୍ରିନାଥ ମେଳା ବଢ଼ୁଛେ। ମୁଇଁ ସସ୍ମିତା ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ କରୁଛେଁ ଆମର୍ ତ୍ରିନାଥ ମେଳାକେ। ଚାଲୁନ୍ ଦେଖମା ଆଜିର ତ୍ରିନାଥ ମେଳା। ଯଦି ଆପଣମାନଙ୍କୁ ଭଲ୍ ଲାଗ୍ବା ବେଲେ ଆପଣମାନେ ଲାଇକ୍ କରିବେ, ନିଜର ଫ୍ୟାମିଲି ମେମ୍ବରମାନଙ୍କ ସାଙ୍ଗେ ସେୟାର ବି କରିବେ, କମେଣ୍ଟ ବି କରିବେ। ମୋର୍ ଚ୍ୟାନେଲ୍ ସସ୍ମିତା କୁମାରୀ ସମ୍ବଲପୁରୀ ବ୍ଲଗ୍କେ ସବସ୍କ୍ରାଇବ୍ ବି କରିନେବେ, ନାଇଁ ଭୁଲବେ। ଇହାଦେ ହେଲାନ ଇଟା ବେଲବୁଡ଼ର 5:30। ବାମନ ଘରର କାକା ଆଉ ପୂଜାରୀ ଆସିଗଲେନ। ଆଉ ଇଟା ବାମନ ଘର କାକା ମୁର୍ଜରେ ଝୁଣ୍ଟି ପକଉଛନ୍। ତାର୍ ପରେ ଷ୍ଟାର୍ଟ କରିବେ ପୂଜାକେ। ଇଟା ଆମର୍ ବିୟୁଟି ଆଉ ସାନଭି ଦୁଇ ଜଣ ମୋର୍ ପିଉସାର ଆଖି ପାଖେ ବସିଛନ୍ ଦେଖୁନ୍। ଚାଲୁନ୍, ପୂଜା ଷ୍ଟାର୍ଟ ହେଲାନ, ଏତକର ଦେଖମା। यावत् पूजां करिष्ये यावत् पूजां चन्दनसिन्दूरं सुन्दरतनु तन्मङ्गलं श्रीफलं तन्मङ्गलरूपां मीनोतुरुचिरो सारावुलेखाम्बरं श्रीनीलाचलनाथ सर्वगणं त्वं पूर्णब्रह्मं वरे। ॐ अग्नि ज्योति रवि ज्योति चन्द्रज्योति तथैव च ज्योतिषामञ्जनं देव दीपोऽयं प्रतिगृह्यताम्। चन्दनस्य महापुण्यं चन्दनं पापनाशनम् आपदं हरते नित्यं लक्ष्मीर्वसति सर्वदा। दीपोपरि चन्दनं सिन्दूरं दीपोपरि पुष्पं दीपोपरि पुष्पं दीपोपरि पुष्पं नमः। आसनशुद्धिं देवता आसनग्रहणविनियोगं पादाकरणं दृश्यं दक्षप्रजापतिऋषि त्रिष्टुप्छन्दं पादासनग्रहणविनियोगं पञ्चधारयमं देवी पवित्रं मादनं कुरु अपसरकं तु ते भूतादि भूता भुवि संस्थिता ये भूतां विघ्नवरदस्ते नन्तु मां शिवाज्ञयाः। ॐ मामे गुरुभ्यो नमः, परमगुरुभ्यो नमः, परापरगुरुभ्यो नमः, परमेष्ठिगुरुभ्यो नमः, दक्षिणे धर्माय नमः, ॐ ज्ञानाय नमः, वैराग्याय नमः, ऐश्वर्याय नमः, ॐ अधर्माय नमः, अज्ञानाय नमः, अवैराग्याय नमः, अनैश्वर्याय नमः, आनन्दकरताय नमः, शरीरनाळाय नमः, ॐ इन्द्रादीं दशदिक्पालेभ्यो नमः, ॐ गङ्गायै यमुनायै सरस्वती मा भावयामि मत्रागच्छ देवी सुरेश्वरी भगवती कम्बे त्रिभुवनतारिणि हरहरतरङ्गे शङ्करवासिनी मोरे तुवि मोरे मम मतिरासा तव पदकमले। ॐ अपवित्रं पवित्रो वा सर्वे वस्त्रां वसुधिवाम्यं वरिपुण्डरीकाख्यं दुर्गतिः। ॐ नमो नमः। वेदावमेकं पुरुषो महन्तं मादित्यवर्णं तमसं पुरस्तत् त्वमेव विदिताश्च मृत्युमेति नन्दपन्थां विद्यते मयनाय। ॐ अस्तः पुष्पेषु किञ्चित् गङ्गाजलं, चन्दनेषु गङ्गाजलम्, अक्षतेषु गङ्गाजलं, सह उपकरणेन गङ्गाजलं मार्जनं कुर्यात्। नमो नमः। ॐ प्रथमतः गायत्री मंत्र उच्चारणं कुरु। ॐ भूर्भुवस्व तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नं प्रचोदयात्। त्रिदेवता धारणं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ नमः लक्ष्मीनारायणाभ्यां नमः, उमामहेश्वराभ्यां नमः, शशिपुरन्दराभ्यां नमः, वाणीहिरण्यगर्भाय नमः, ग्रामदेवादेवीभ्यो नमः, इष्टदेवादेवीभ्यो नमः, कुलदेवादेवीभ्यो नमः। स्वदेवतां पूजयामि ध्यायामि। नमो नमः। ॐ प्रथमतो रक्तपुष्पेषु गणपतिं पूजय। गणेश गणनायक दुःखहरं हरसुत विघ्नसाको विद्यावरं वरदेव ऐश्वर्य प्रदानकरं प्रणमामि गणेश सुसिद्धिकरं, प्रणमामि गणेश सुसिद्धिकरं, प्रणमामि गणेश सुसिद्धिकरम्। ॐ वक्रतुण्ड महाकाय सूर्यकोटि समप्रभव निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। अभिप्रेतार्थसिद्ध्यर्थं पूजितूय सुरासुरे सर्वविघ्नविनाशाय गणाधिपतये नमः। आयुर्देहि यशो देहि श्रियं देहि त्वमेव च पुत्रं पौत्रं प्रपुत्रं च देहि मे गणनायकं। वक्रतुण्डाय लम्बोदराय ईशपुत्राय मुषिकवाहनाय कुमारगुरुवे पार्वतीनन्दनाय द्वैमातुराय लम्बोदराय सर्वसिद्धिप्रदायकाय इदं नमो नमः। लम्बोदकं विमलं च सुगन्धिपरिवारितं इदं स्नानमयोगेभ्यं गृहाणां परमेश्वरो चन्दनं वलयरभूतं कस्तूर्यं संस्कृतं कर्पूरेण समाधिकृतं गृहीत्वां गणेशाय नमो नमः। ॐ करे वदनमण्डितोजवखण्डितपूरणपण्डितज्ञानघनं गिरिनन्दिनिनन्दनसुरनिकन्दन सुरपुरचन्दन कीर्तिकरं मृगलक्षणभूषणवीरविचक्षण जनप्राणरक्षण पाशधरं जय हे गणनायक खरगणघालक दाससहायक विघ्नहरं दाससहायक विघ्नहरं दाससहायक। ॐ विष्णवे नमः। विक्षरं रोक्षरं महामुद्रां धूपं दीपं शुद्धिं परस्मै रसोरूपं गच्छासु मनोहरम् आग्रेयं सर्वदेवानां धूपूयं प्रतिगृह्यतां दीपूयं प्रतिगृह्यतां। भूर्भुवस्व कलशवाही च गणेशादिकं च देवतां धूपं दीपं नमो नमः। नभ्याङ्मासिकं दरिक्षं शिष्णुभ्यौ समवर्धनम्। पतिभ्यामुमिति संसौत्रां तथा लोकां बकलमयं भगवति वासुदेवाय गणेशाय लम्बोदराय ॐ प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा प्राणाय स्वाहा समानाय स्वाहा नैवेद्यं स्वाहा नैवेद्यां ते निगमाचमनीयं प्रमुखं पुनराचमनीयं सदा नमः। ॐ ये तु यत्रिपुरं हरेण हरिणा व्याजनुबले भद्रतां सत्कोगारि भवद्भवेन भुवनं शेषेण दरदोदरां पार्वत्यं महिषासुरं प्रमदमे सिद्ध्यादिवं सिद्ध्ययो ध्यातपञ्चविशीखविस्फटितये पायाश्वनादाननं। नमो नमः। प्रथम प्रपूज्य गणपति लंबोदर महाराज की जय। ॐ पुण्यां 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 एवं राष्ट्रविद्यावयामुच्यतां ब्राह्मणेभ्य शुभं भवतु रात्रिप्रयाणं शान्तिर्भवतु। नागस्रोतस्यहं पीतवासुदेवं तस्य ललितानां तस्य जातुकुमारस्य वीरेश्वरनामस्य श्रद्धानाम विक्रम। इदं विक्रमनामस्य तस्य भग्नी भारती नाम्नि अन्य इदं नाम्नि कुटुम्बेषु परिवारवर्गेषु अत्र सर्वविधोन्नति फलप्राप्त्यार्थं श्रीमन्त्रिनाथठाकुर ब्रह्मा विष्णु महेश्वर पूजनं कर्मणेः अत्र इत्यादि कारवारां देवनक्षत्राणि आश्विन्यमासे शुक्ले पक्षे शुक्लाध्याय पञ्चम्यायां तिथौ आदित्यवासरे इदं स्व धनिष्ठनामस्य नक्षत्राणां परिमितेः रविचन्द्रलग्ने स्वः नामसगोत्राणां स्वपरिमितेः चन्द्रस्य पितवासनामस्य परिवारवर्गस्य कुटुम्बेन विविधौन्नतिफलप्राप्त्यार्थं दैवी दुर्विपाक दुष्टज्ञां निवारणार्थे पूजनं कर्मणे संकल्पनीयं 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 पूर्वीयः अस्मिन् संकल्पे कर्मणि सिद्धिरस्तु यावन्तो शुभं भवतु शुभं भवतु शुभं भवतु। प्रथमतु ब्रह्मचिन्तनम्। ॐ चतुर्बाहु ऋग्वेदातां चतुर्वेदं मधुमखौ सामवेदं अथर्वाणम् अथर्वादिविस्मृताम्। ॐ नमो ब्रह्मण्य देवाय को ब्रह्मण्यहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। ॐ ब्रह्मोभ्यां स्थापयित्वा ॐ नमो नारायणाय वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। विष्णु भगवान् स्थापयित्वा ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्तीय मामृतातं नमो नमः। ॐ स्थापयित्वा गङ्गोदकं निर्मलं च सुगन्धिपरिवारितं तस्य स्नानमयूरं देवत्मां विश्वसन्निधो भूर्भुवस्व भगवते वासुदेवाय ब्रह्मा विष्णु महेश्वराय इदं पञ्चमृतं पयो दधि घृतं चैव मधुचं शर्करायुतं पञ्चमृतमया दत्तां स्नानार्थे प्रतिगृह्यतां ब्रह्मा विष्णु महेश्वराय। ॐ बिल्वपत्रेषु शोधनं कुर्यात्। नमो नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। गुरुब्रह्मा गुरुविष्णु गुरुदेव महेश्वरं गुरु साक्षात् परं ब्रह्मं तस्मै श्री गुरवे नमो भगवते वासुदेवाय। पञ्चामृतेन स्नापयामि पुनः स्नापयामि। ॐ उपवस्त्रं समर्पयामि। यज्ञेन यज्ञं मययं च देवस्तानि धर्माणि प्रचलन्यासन्ति हनाथमहिमानं सचन्द्रो यत्रो सख्यास्यं देवां नमो नमः। चन्दनस्य महापुण्यं चन्दनं पापनाशनम् आपदं हरते नित्यं लक्ष्मीर्वसति सर्वदा। ॐ सिन्धुरीव प्राध्वनि सुवना शोभात् प्रमियं पतियं द्यौः घृतस्य धारां वरुषो नवामि। अष्टाभिनन्दो विपिम्बमानं ब्रह्मा विष्णु महेश्वराय नमो नमः। इदं यज्ञेन यज्ञं मययं च देवस्तानि धर्माणि प्रथमन्यासनते अनाथमहिमान सचन्द्रौ यत्रो साध्यास्यन्ति देवान्। उपवस्त्रं समर्पयामि यज्ञेन। यशसमत्यवां पृथिवीं यशचन्द्रां बृहस्पतिं यशो बतश्च मावीनं। तुलसीपत्रजोडे। ॐ हरे मुरारे मधुकैटभारे हे नाथ नारायण वासुदेवं जीवे पिबस्वा मृतमेतदेव गोविन्द दामोदर माधवेति गोविन्द दामोदर माधवेति गोविन्द दामोदर माधवेति। ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। फलमूलानि समर्पयामि। जाफलि गिरिजाफलाम् अपुष्पायति पुष्पिणि बृहस्पतिं प्रसुतस्तारो मुञ्चत्सम्बसहितं फलमया देवं स्थापितं पुरुषत्सव तेन मे सुफलां व्याप्ते भवे जन्मनि जन्मनि भूर्भुवस्वः। श्रीमं भगवते वासुदेवाय फलमूलानि समर्पयामि। नमो नमः। ॐ बिल्वपत्रं पुष्पं गृहीत्वा नमो नमः। ॐ दत्तपर्णाय नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै मकाराय नमः शिवाय। मन्दाकिनी सलिलचन्दन चर्चिताय नन्देश्वर प्रमथनाथ महेश्वराय मन्दारपुष्प बहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरी वदनाय वृन्द सूर्याय कक्षाध्वरनाशकाय श्रीनीलकण्ठाय प्रीषद्भयाय। तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भो भवगौतमाद्य मुनीन्द्रदेवार्चितशेखराय चन्द्रारकवहिष्मा नरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय दीनान्तवस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। तुलसी हेमरूपञ्च रक्तरूपाञ्च मञ्जरी भवमोक्षं प्रदातुभ्यं मर्मयामि हरिप्रियां नमो नमः। ॐ श्रीमन्पुस्तकपूजनं भगवते वासुदेवाय नमो नमः। ॐ किञ्चिच्चन्दनं दद्यात् नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय नमो भगवते वासुदेवाय नमो नमः। नमो ब्रह्मण्यदेवाय नमो ब्रह्मण्यहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशपतितं सोऽयं यथा गच्छन्ति साधयो सर्वदेव नमस्कारं केशवं प्रतिगच्छति। ॐ स्वस्ति नो इन्द्र बुधस्रवां स्वस्ति नो पूषा विश्ववेदः स्वस्ति नो सारथ्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिं दधातु। येन बद्धो परिरागा दानवेन्द्रं महाबलं तेन त्वाम् अपि बध्नामि रक्ष मां चरमाचर। ॐ श्रीश्च दें लक्ष्मीश्च पत्न्याम् अहोरात्रीं पार्श्वें नक्षत्राणि रूपमस्मिन्दुर्यान्तं विष्टनिशानं ममैशानं सर्वलोकमयैशानम्। भगवान ॐ त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव। ॐ अद्य मयि सफलं जन्मम् अद्य मयि सफलं जन्म इदस्यामि महाप्रभु दरिद्रं जीवनं मम पापोऽहं पापकर्माहं पापात्मां पापसम्भवं त्राहि मां पुण्डरीकाक्षं सर्वपापहरो हरि सर्वदुःखं हरो हरि सर्वक्लेशहरो हरि। ॐ किञ्चित् वेदपूजा। ॐ ऋग्वेद यजुर्वेद सामवेद अथर्ववेद। ॐ वेदामवेदं पुरुषोऽहं मादित्यवर्णं तमसं पुरस्तात् त्वमेव विदित्वाश्च मृत्युमेति नन्यपन्थां विद्यते मयनाय। ॐ श्रीमन् ब्रह्मा सम्भुवे पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं सुवर्णं लक्ष्मीकान्तं कमलनयनं योगिविज्ञानगम्यं वन्दे विष्णो भवभयहरं सर्वलोकैकनाथं। शिवं ब्रह्मा विष्णु महेश्वराय त्रिनाथ ठाकुराय नारिकेलाक्षचन्द्रिकां समर्पयामि। नमो नमः। कायेन वाचा मनसेन्द्रियैर्वा। वृद्ध्यत्वमादां प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेव समर्पयामि। नारायणायेव समर्पयामि। नारायणायेव समर्पयामि। ॐ इष्टदेवता चिन्तनम्, ॐ गुरुचिन्तनम्, ॐ श्रीमनिष्ठकुलदेवता चिन्तनम्, मातृपितृदेवता चिन्तनम्। पुस्तक मातृ ଏଇଟା ଥିଲା ତ୍ରିନାଥ ମେଳାର ପହଲା ଭାଗ। ଫେର୍ 2 ନମ୍ବର ଭାଗରେ ବାକିଟା ଦେଖ୍ମା। ହେତ୍କି ବେଲ୍ ତକ୍ ରହେଲି।